अथ एकविंशोऽध्यायः। वृषराशेः मृगशिरा नक्षत्रस्य द्वितीयचरणम्। शिव उवाच कान्यकुब्जे शुभे देशे कश्चिच्च नन्दने पुरे बोधशर्मा द्विजश्चासीत् भिक्षुवृत्तिस्तु निर्धनः पराणं भुज्यते नित्यं परप्रेष्यरतः सदा तस्य पत्नी समाख्याता वाधमा नाम वै पुरा जन्मतो मरणं यावत् पराणं भुज्यते च वै नरके पतनं तेन तयोर्जातं प्रतिग्रहात् बहुवर्षसहस्राणि प्रवासो नरके भवत् नरकान् निःसृतो देवी काकश्चैव मृगो भवत् पुनर्वैमेष योनिश्च पूर्वकर्म विपाकतः ततो वै मानुषो जातो मध्यदेशे वरानने रोगवान् नृत्यशीलश्च पुत्रकन्या विवर्जितः पराणं प्रत्यहं भुङ्क्ते श्राद्धं नैव कृतं पुरा अतो वंशस्य विच्छेदः फलं चैव तु पूर्वजं शान्तिं तस्य प्रवक्ष्यामि पूर्वपापक्षयो यतः गायत्री जातवेदाभ्यां द्विलक्षं जापयेच्छिवे ततः पापविशुद्धे स्यात् दशांशं हवनं यदा भोजनं देवि कर्तव्यं ब्राह्मणान् भोजयेत् ततः शतसङ्ख्यान् द्विजान् शुद्धान् गृहस्थानपि भक्तितः वृषमेकं प्रदद्यातु नीलवर्णं विभूषितम् एवं कृतेन सन्देहो रोगनाशो भवेत् ध्रुवम् पुत्रस्तु जायते देवी वन्ध्यत्वं च प्रणश्यति इति एकविंशोऽध्यायः।